एषा ईपीजी पाठशाला वर्तते। अस्यां भवतां स्वागतम्। अहम् अस्मि रामकुमार शर्मा, राष्ट्रीयसंस्कृतसंस्थानस्य जयपुरपरिसरस्य साहित्यविभागे आचार्यः। अत्र निर्धारितः ग्रन्थः वर्तते नाट्यशास्त्रं। तत्रापि तस्य षष्ठः अध्यायः भवद्भिः अध्येतव्यः। अयं षष्ठः अध्यायः 8 पाठेषु विभक्तः वर्तते। तत्र प्रथमः पाठः अद्य भवतां पुरः उपस्थाप्यते। प्रथमे पाठे भवन्तः मुख्यरूपेण भरतस्य विषये, ततश्च भरतं प्रति आत्रेयादिभिः मुनिभिः रसभावादि विषये ये प्रश्नाः विहिताः तेषां विषये एवं संग्रहविभागस्य च विषये ज्ञास्यन्ति। संग्रहः कः पदार्थः, कारिका का, एवं निरुक्तं किम् इति। संग्रहः कारिका निरुक्तम् इति किम् उच्यते? संग्रहादिः शब्दस्य संज्ञा वर्तते अथवा अर्थस्य इति। एतत् सर्वं भवद्भिः यत्र ज्ञास्यते। एवं संग्रहस्य नाट्यवस्तुनः यः संग्रहः भवति तस्य विभागाः यत्र प्रतिपादिताः, तत्र रसः कतिविधः, नाट्यांगानि कतिविधानि सन्ति, तत्रापि रसस्य कति प्रकारत्वं भवति। एवं संक्षेपेण इदमेव वक्तुं शक्यते यत् नाट्यवस्तूनां यः संग्रहः विहितः तस्य संग्रहस्य विभागः अत्र विस्तरेण ज्ञास्यते। एवं संक्षेपेण विवेचनीयं वस्तु वर्तते भरतमुनेः परिचयः। भरतं प्रति आत्रेयादिमुनीनां 5 प्रश्नाः एवं च निरुक्तस्य संग्रहस्य कारिकायाश्च परिचयः एतदेव प्रथमे पाठे कल्पितं वर्तते। इदानीम् आगच्छन्तु भवन्तः। अग्रे पुनः विषयोपरि ध्यानं दद्मः। रसभावादि विषये मुनीनां प्रश्नाः। भरतेन रसभावादि निरूपणस्य प्रतिज्ञा च इति पाठ्यांशस्य प्रमुखं नाम वर्तते। इमं पाठ्यांशम् अहं विभिन्नेषु भागेषु कल्पितवान्। तत्र मुख्यरूपेण अत्र 3 विषयाः सम्यक् रूपेण ज्ञातुं शक्यन्ते। प्रथमः अंशः वर्तते भरतमुनिः तदीयं नाट्यशास्त्रं च। द्वितीयः अंशः वर्तते मुनीनां रसभावादि विषये प्रश्नाः। तृतीयः अंशः अस्ति भरतेन रसभावादि निरूपणस्य प्रतिज्ञा। एष तृतीयः यः अंशः वर्तते स अंशः विभिन्नेषु
प्रभेदेषु विभक्तः वर्तते, यथा संग्रहः, कारिका, निरुक्तम, नाट्यवस्तु संग्रह विभागः एवं रसस्थायी, व्यभिचारी, सात्विक, अभिनय, धर्मी, वृत्ति, प्रवृत्ति, सिद्धि, स्वर, आतोद्यगान, रंग संग्रह विभागः इति तृतीयांशस्य उपविभागाः ये सन्ति। तत्र चतुर्थः यः उपविभागः वर्तते नाट्यवस्तु संग्रह विभागः, तस्य इमे पुनः उपविभागाः सन्ति। मुख्यरूपेण अत्र विचारितं वर्तते भरतेन नाट्यशास्त्रस्य षष्ठाध्याये पूर्वं निरूपितम् इदं। ये मुनयः आसन् ते मुनयः पञ्चप्रश्नान् कृतवन्तः। तत्र पञ्चानां प्रश्नानां समाधानं भरतेन कथं कृतं सम्पूर्णे नाट्यशास्त्रे इति विचारितं वर्तते अत्र। तत्र केषाञ्चन प्रश्नानां समाधानं तु सप्तमाध्यायादौ भवति, किन्तु केचन ये प्रश्नाः सन्ति ते अत्र समाहिताः भवन्ति। अत्र पूर्वं भरतः तदीयं नाट्यशास्त्रं च इति पूर्वं ज्ञातव्यम्। भारतेतिहासे भरतनाम्ना नैके महापुरुषाः श्रूयन्ते, यथा दाशरथिः भरतः, शाकुन्तलेयो भरतः, जडभरतः, मुनिभरतश्च। तत्र मुनिभरत एव नाट्यशास्त्रस्य रचयिता वर्तते। अस्य काल ईस्वी पूर्व 5वीं शताब्दी मन्यते। भरतमुनेरिदं नाट्यशास्त्रं 37 अध्यायेषु विभक्तं, यत्र नाट्यसंज्ञकस्य पञ्चमवेदस्य उद्भवेन सह सांगोपांगं विवेचनं वर्तते। नाट्यशास्त्रस्याध्यायानां 37 संख्यायाः दर्शनेन ज्ञायते यद् भरतः 37 तत्त्वानां प्रतिपादकेन कश्मीरशैवागमेन प्रभावित आसीत्। इदम् अभिनवभारत्याः अनेन श्लोकेन स्पष्टं भवति। तत्र श्लोकः वर्तते 37 जगत् गगनावभास संविन्मरीचिचयचुम्बित बिम्बशोभं 37 भरतसूत्रमिदं विवृण्वन् वन्दे शिवं श्रुति तदर्थ विवेकी धाम। नाट्यशास्त्रस्य क्वचित् पाठे 37 अध्यायाः सन्ति, अतएव अभिनवभारत्यां 37 इत्यपि पाठान्तरं लभ्यते। नाट्यशास्त्रस्य प्रामाणिकी संस्कृत टीका अभिनवभारती मूलस्य रहस्यं सम्यक् प्रतिपादयति। यदि अभिनवभारती न भविष्यत् तदा अनेकत्र नाट्यशास्त्रस्य विभावानुभाव व्यभिचारी संयोगाद् रसनिष्पत्तिः इति रससूत्रं, रसस्य निरूपिता भेदाश्च ये लभ्यन्ते। तत्र अस्मिन् पाठे षष्ठाध्याये मुनिकृतानां प्रश्नानाम् उत्तरदानार्थं भरतमुनिना कृतायाः प्रतिज्ञायाश्च मुख्यतो निरूपणं विधीयते। मुनीनां रसभावादि विषये प्रश्नाः। प्रथमाध्यायम् आरभ्य पंचमम् अध्यायं यावत् भरतेन नाट्यवेदस्य उद्भवः, नाट्यसम्बद्धस्य पूर्वरङ्गस्य च विधिर्वर्णितः। एवं पूर्वरङ्गविषयम् अवगत्य आत्रेय प्रमुखा मुनयः भरतं प्रति 5 प्रश्नान् कुर्वन्ति। तत्र प्रथमः प्रश्नो रसविषयो वर्तते। प्रथमाध्याये नाट्यस्य उद्भवः वर्णितः। तत्र ऋग्वेदात् पाठ्यस्य, सामवेदात् गानस्य, यजुर्वेदात् अभिनयस्य, अथर्ववेदात् रसस्य च ग्रहणं विधाय विधात्रा नाट्यनामकः पंचमः सार्ववारणिको वेदो रचित इति चर्चा कृता। तत्र पाठ्यगानाभिनयाः प्रसिद्धाः, किन्तु प्रकृते रसपदेन कः पदार्थो विवक्षित इति ज्ञातुं न शक्यते। लोके हि षाडवादयो मधुरादय एव वा रसपदेन बोध्यन्ते, किन्तु रसान् अथर्वणादपि इत्यत्र प्रथमाध्याये अथर्ववेदाद् यस्य रसस्य ग्रहणस्य चर्चा वर्तते
स रस्यते आस्वाद्यते इति रसः इति व्युत्पत्त्या रसनीयत्वेन रसपदवाच्य साडवादि रूपः रसपदवाच्य मधुरादि रूपो वा न भवितुम् अर्हति। येपि शृंगार रस संभवः इत्यत्र चतुर्थाध्याये ततो रौद्ररसं श्लोकम् इत्यत्र पंचमाध्याये च एवमादौ ये शृंगारादयः प्रयुक्ताः ते रसपदेन कथम वाच्या भवितुम् अर्हन्ति। रसशब्दो द्विधा निष्पद्यते तत्र चुरादेः रस आस्वादन स्नेहनयोः इति रसयतेः निष्पन्नो रसशब्दो लौकिकं मधुरादि रसं बोधयति। यदि कर्मणि प्रत्ययः तदा रसनेन्द्रिय विषयोऽर्थः ग्राह्यः यो रस्यते स रस इति। यदि भावे प्रत्ययस्तदा रसनं रस इति व्युत्पत्तौ सत्याम् आस्वादो अर्थः। यदि तु रसशब्दे इति बहुवादिकात् रसतेः रसशब्दो मन्यते तदा कर्मणि प्रत्यये यो रस्यते शब्देन बोध्यते सः भावे च रसनं शब्दनं शब्देन बोधनं शाब्दी प्रतीतिर्वा रस इत्यर्थः भवति। एवं रसपदार्थ विषये भवति जिज्ञासा यद रसशब्देन के पदार्थाः स्वीकरणीयाः। रसानां रसत्वं रसपदवाच्यत्वं केन कारणेन रसपदस्य प्रवृत्ति निमित्तं किं वेति भवति प्रश्नः। रसो नाट्येषु खिन्नां रसभावेषु इत्यत्र भरतेन रसं प्रति आदरातिशयः प्रदर्शितः इति प्रधानम् इति रसविषयकः पूर्वं सूचितोपि पुनः प्रश्नो युज्यते। एवं रसपदार्थ विषये भरतं प्रति मुनीनां प्रथमः प्रश्नः प्रश्नोपक्रमः एवं कृतः षष्ठाध्याये। पूर्वरंगम विधिं श्रुत्वा पुनराहुर्महत्तमाः मुनयो भरतं सर्वे प्रश्नान् पंच ब्रवीहि मे। ये रसा इति पठ्यन्ते नाट्ये नाट्य विचक्षणैः रसत्वं केन वा तेषाम् एतदाख्यातुमर्हति। अत्र पठ्यन्ते इति प्रयोगेन रसशब्दस्य शब्दार्थकादपि रसधातोः निष्पत्तिः सूचिता इति प्रतीयते। अतएव शब्द प्रादुर्भाव इति शब्दो रस इति पठ्यन्ते इति अभिनव भारती वचनेन प्रतीयते। एवं रस विषयकः प्रथमः प्रश्नः कृतः मुनिभिः भरतं प्रति। भाव विषयो द्वितीयः प्रश्नः वर्तते। अत्रावान्तराः चत्वारः प्रश्नाः सन्ति। यद्यपि नाट्योत्पत्ति कथन प्रसंगे भावा न चर्चिताः तथापि खिन्नाम् इति पूर्वोक्ते पद्ये केचन भावाः रसः भावेन अभिहिताः। ते च भावाः रससहचारित्वेन कथम उक्ताः इति प्रथमः प्रश्नः। किं पाठ्यगानादयः एव भावा उतान्ये सन्ति इति द्वितीयः प्रश्नः। भाव शब्दस्य निर्वचनं व्युत्पत्तिः किं वर्तत इति तृतीयः प्रश्नः। तत्रापि किं भवन्ति उत्पद्यन्ते इति भावाः इति भावयन्ति इति भावाः इति वा व्युत्पत्तिः। भावयन्ति इति पक्षे भावयन्ति पदस्य कोऽर्थः उत्पादयन्ति इति व्याप्नुवन्ति बोधयन्ति इति वा अर्थः। भावाः कं पदार्थम् उत्पादयन्ति व्याप्नुवन्ति बोधयन्ति वा इत्युत्पादनस्य व्यापनस्य बोधनस्य वा कर्म विषये चतुर्थः प्रश्नः। एवं भाव विषये चत्वारः प्रश्नाः एवं अभिहिता ध्वनिताश्च। भावाश्चैव कथं प्रोक्ताः किं वा ते भावयन्ति हि इति। अत्र च शब्देन अपि शब्देन च भाव विषयाः चत्वारः प्रश्नाः कृताः इति अभिनव भारत्यां स्पष्टं वर्तते। एवं भाव विषयाः चत्वारः रस विषयकश्च एकः इति संकलय्य पंच प्रश्नाः सन्ति। तत्र भरतेन रस विषय एव प्रश्नः षष्ठाध्याये समाहितः। भाव विषयास्ते सप्तमे समाहिताः। संग्रहः कः पदार्थः इति संग्रह विषये तृतीयः प्रश्नः। कारिका कः पदार्थः इति कारिका विषयः चतुर्थः। निरुक्तं कः पदार्थः इति निरुक्त विषये पंचमश्च प्रश्नो वर्तते। इमे संग्रहादि विषयाः त्रयः प्रश्नाः। संग्रहं कारिकां चैव निरुक्तं चैव तत्त्वतः इति वचनेन सूचिताः। अथवा एषा पंचप्रश्नी कथं समुत्तरणीया इति विधिरपि मुनिभिः उच्यते। संग्रहं कारिकां चैव
निरुक्तं चैव तत्त्वतः इति रसभावानां तात्विकं निरूपणं भवता भरतेन संग्रहेण उद्देश्येन कारिकया लक्षणेन निरुक्तेन परीक्षया निर्वचनेन च कर्तव्यम् इति मुनीनां प्रश्नस्य अभिप्रायः वर्तते। यदि कश्चन पदार्थः उद्देश्य लक्षण परीक्षाभिः निरूप्यते तदा स सम्यक् ज्ञातो भवति। यदि एवं निरूपणं न भवति तदा पदार्थो यथार्थ रूपेण ज्ञातुं न शक्यते। अतएव तत्त्वतः इति पदं प्रयुक्तम्। ततश्चास्मिन् पक्षे रस विषय एको भाव विषयाश्च चत्वारः प्रश्ना इति पंच प्रश्ना भवन्ति। तत्र पूर्व पक्ष एव समीचीनो भाति। अतएव भरतेनाग्रे संग्रहादीनामपि स्वरूपम् उच्यते। एवं मुनिभिः भरत मुनिं प्रति पंच प्रश्नाः कृताः। एते रसभावादि विषयाः वस्तुतः पूर्वमेव उक्ताः तथापि यत्र तेषां विस्तरः इत्याह अभिनव भारती। एवं पंच प्रश्नाः ये कृताः तेषां विषये अत्र अभिहितम्। पंच प्रश्नान् श्रुत्वा भरतेन रसभावादि निरूपणस्य प्रतिज्ञा विधीयते। पंचानां प्रश्नानाम् उत्तराणि दातुं भरतेन प्रतिज्ञायते। सहैव संग्रह कारिका निरुक्त पदार्थापि सोदाहरणं निरूप्यन्ते। तत्र बुद्धिवैशद्याय संग्रहस्य नैकानि उदाहरणानि दीयन्ते। मुनीनां प्रश्नान् निशम्य भरतो वदति यद् यथा भवद्भिः रसभाव विषये पंच प्रश्नाः कृताः तथैव अहम् उत्तराणि कथयामि। रसभावयोः तत्त्वतो निरूपणं संग्रह कारिका निरुक्तैरेव कर्तुं शक्यते। विस्तरेण तु तन्न संभवति यतः शास्त्राणि शिल्पानि च अनन्तानि सन्ति। एवं सर्वशास्त्र शिल्पमयत्वेन नाट्यम् अनन्तं विद्यते। नाट्यतत्त्वेषु कस्यचन एकस्यापि सीमा निर्धारयितुं न शक्यते। संग्रहादि रूपम् उपायं विहाय रसभावयोः अपि विवेचनम् अनन्तत्वेन न संभवति। अतो निरूपणार्थं संग्रहादिः एव उपाय आश्रियते। उक्तं नाट्यशास्त्रे तेषां तु वचनं श्रुत्वा मुनीनां भरतो मुनिः प्रत्युवाच पुनर्वाक्यं रसभाव विकल्पनम् अहं वः कथयिष्यामि निखिलेन तपोधनाः संग्रहं कारिकां चैव निरुक्तं च यथाक्रमं न शक्यमिह नाट्यस्य गन्तुमन्तं कथञ्चन कस्मात् बहुत्वात् ज्ञानानां शिल्पानां चाप्यनन्ततः एकस्यापि न वै शक्यमन्तं ज्ञानार्णवस्य हि गन्तुं किमुत सर्वेषां ज्ञानानाम् अर्थतत्त्वतः। एवम् अत्र रसभाव विकल्पनम् इति पदस्य रसभावाः विकल्प्यन्ते निश्चीयन्ते अनेन इति रसभाव विकल्पनं रसभावयोः निश्चायकं वाक्यम् इत्यर्थः वर्तते। अन्तशब्दश्च निश्चयो अर्थः। ज्ञानानाम् इति पदस्य व्याकरणादीनि शास्त्राणि अर्थः। शिल्पपदेन चित्रपुष्पादि कर्मणां ग्रहणं वर्तते। कथञ्चन इति पदेन सूच्यते यत् संग्रहादि रूपम् उपायं विहाय रसभावादि निरूपणं कर्तुं न शक्यते। यथाक्रमम् इत्यनेन प्रतिज्ञायते यद् येन क्रमेण उद्देश्यः तेनैव क्रमेण विवेचनं भविष्यति। एवं मुनीन् प्रति अभिधाय भरत मुनिः अग्रे संग्रहादि स्वरूपं सोदाहरणम् एवम् आह। तत्र संग्रहस्य लक्षणं पूर्वम् उच्यते। किंत्वल्पसूत्रगूढ़ार्थम् अनुमानप्रसाधकं नाट्यस्यास्य प्रवक्ष्यामि रसभावादि संग्रहम् विस्तरेणोपदिष्टानाम् अर्थानां सूत्रभाष्ययोः निबन्धो यः समासेन संग्रहं तं विदुर्बुधाः। अत्र किंत्वल्प इति प्रथमेन श्लोकेन संग्रहस्य लक्षणम् उच्यते। अस्य श्लोकस्य अयम् अर्थः अहं भरतः रसभावादयः संगृह्यन्ते अनेन इति रसभावादीनां संग्रहम् उद्देश्यं प्रवक्ष्यामि कथयिष्यामि। कीदृशं संग्रहं तो अल्पसूत्रगूढ़ार्थम्। अल्पो नाममात्रेण उद्देश्यतया संकुचितः भवति। सूत्रं लक्षणं
तद्रूपः गूढ़ो अर्थो यत्र तम उद्देश्य रूपम संग्रहम अथवा अल्पसूत्र ग्रंथार्थम इति गूढ़स्थाने ग्रंथपाठो मन्यते। तदा सूत्रग्रंथयोः लक्षणपरीक्षयोः यः लक्ष्यपरीक्षितव्य लक्षणः स्वल्पः संकुचितो नाममात्रेणोद्देश्यतया यत्र इति अभिनव भारती सम्मतः अर्थः बोध्यः। पुनः कीदृशं संग्रहं तो अनुमान प्रसाधकम्। अनुमानस्य केवल व्यतिरेकी रूपायाः अनुमितेः केवल व्यतिरेकिनः लक्षणस्य आश्रयत्वेन केवल व्यतिरेक्यनुमानस्य प्रसाधकं प्रकृष्टं साधकम् आश्रयत्वादि सिद्धि रूप हेत्वाभास शंका निवारणेन सहायकं जनकं वा इति अर्थः। अयं भावः पदार्थानां सम्यक् निरूपणस्य रीतिः त्रिधा प्रसिद्धा वर्तते। पूर्वं निरूपणीयानां पदार्थानां नामानि उच्यन्ते। नाममात्रेण पदार्थ कीर्तनम् उद्देश्य उच्यते। यथा पृथ्वी जलं तेजः वायु इत्यादि रूपेण नवानां द्रव्याणां नाममात्रेण उल्लेख रूपः उद्देशः नवन्याय वैशेषिकयोः प्रसिद्धो वर्तते। ततः गंधवती पृथ्वी इत्यादि रूपेण गंधादि रूपाणि लक्षणानि क्रियन्ते। ततो जलादौ अपि गंधस्यानुभवेन गंधरूपस्य पृथ्वी लक्षणस्य परीक्षा क्रियते। यद् गंधः असाधारण धर्म रूपं लक्षणं भवितुम् अर्हति न वेति। जलादौ पार्थिव परमाणु संयोगेन गंधः इति जलादौ पार्थिव परमाणु संयोगेन गंध इति गंधस्य जलादौ नाति व्याप्तिरिति समाधीयते। अव्याप्त्यादि परिहारेण लक्षणस्य स्थापनं परीक्षा भवति। तदेव लक्षणं भरतेन अत्र सूत्र शब्देन उच्यते। गंधरूपादि लक्षणं सर्वेषु पार्थिवादि विकारेषु माल्यगत पुष्पेषु सूत्रमिव अनुस्यूतं भवति। तल्लक्षणं गंधादि रूपम् उद्दिष्टेषु पृथिव्यादिषु पृथिवीत्यादि नाम मात्रेण निर्दिष्टं भवति। पृथिव्या गंधरूपं लक्षणं पृथ्वी रूपे लक्ष्ये उद्देशे तिष्ठत्। पृथिव्या हितर्जलादि पदार्थेभ्यो भेदस्य ज्ञाने साधनं भवति। यथा पृथ्वी जलाद् भिन्ना गंधवत्वात् यन्न पृथ्वी तन्न गंधवत् यथा तेजः इति संपूर्णायाः पृथिव्याः पक्षभूतत्वेन अन्य दृष्टान्तः न संभवति इति गंधरूपं लक्षणं केवल व्यतिरेकी हेतुः भवति। सर्वाणि लक्षणानि इतर भेद बुद्धौ केवल व्यतिरेकी हेतु रूपाणि भवन्ति। अयं केवल व्यतिरेकी लक्षण रूपो हेतुः लक्ष्ये तिष्ठति। यथा गंधः पृथिव्याम् यदि पृथ्वी रूपो गंधस्याश्रयः उद्देश्य रूपेण न उच्यते तदा गंधरूपं लक्षणम् आश्रयासिद्धत्वेन केवल व्यतिरेक्यनुमानं हेत्वाभासत्वेन साधयितुं न शक्नोति। एवं उद्देशः केवल व्यतिरेकुनो लक्षण रूपस्य हेतोः आश्रयासिद्धत्वस्य निराकरणेन केवल व्यतिरेक्यनुमानस्य साधको भवति। अतएव अनुमान प्रसाधकम् इति संग्रह रूपोद्देश लक्षणे प्रोक्तम्। उक्तम् अभिनव भारत्याम् अनुमानं लक्षणं तद्धि केवल व्यतिरेकी रूपम् तस्य च उद्देश्य धर्मिणं प्रकल्पयन् प्रकृष्टः साधकः आश्रयत्वा सिद्धत्व शंका शमनेन पक्षधर्मत्व मूलांग पोषकत्वात् इति। एवं प्रथमं संग्रह लक्षणम् इत्थं फलति। इतर भेदानुमितौ केवल व्यतिरेकी रूपस्य हेतोः आश्रयत्वेन केवल व्यतिरेक्यनुमाने सहायकः जह उद्देशः स एव संग्रह उच्यते। संग्रहस्य इदं स्वरूपम् अन्येषामपि विदुषां सम्मतम् इति विस्तरेणोपदिष्टानाम् इति श्लोकेन प्रदर्श्यते। अस्यार्थो विद्यते यत् सूत्रे अर्थात् लक्षणे भाष्ये अर्थात् परीक्षायां च ये अर्थाः विस्तरेण विवेचिता भवन्ति तेषां संक्षेपेण एकत्र निबन्धः मनीषिभिः संग्रह उच्यते। अत्र सूत्रशब्दः भाष्यशब्दश्च क्रमेण लक्षणस्य
लक्षण विचार रूपायाः परीक्षायाश्च बोधकः इति सूत्रं लक्षणं भाष्यं तद्व्यक्तीकरण रूपा परीक्षा इति अभिनव भारत्या वचनेन स्पष्टम्। एवं उद्देशः एव संग्रह इति मनीषिणां सम्मतिः। तस्य संग्रहस्य उदाहरणं दत्तं, यथा अत्र नाट्यवस्तुनः संग्रहः कृतः वर्तते। रसाभावा ह्यभिनया धर्मी वृत्ति प्रवृत्तयः सिद्धीश्वराः तथा तोद्यम गानम रंगश्च संग्रहः। एवं संग्रहस्य अत्र निरूपणं सोदाहरणं भरतेन कृतम्। अग्रिमः पदार्थः वर्तते कारिका। अस्याः स्वरूपम् एवं प्रतिपादितम्। अल्पाभिधानेनार्थो यः समासे नोच्यते बुधैः सूत्रतः सा तु विज्ञेया कारिकार्थ प्रदर्शिनी। बुधैः यः अर्थः अल्पाभिधानेन अल्पेन शब्देन समासेन संक्षेपेन सूत्रतः सूत्रेण यः असाधारण धर्म रूपः लक्षण रूपः अर्थः उच्यते बोध्यते सा अर्थ प्रदर्शिनी समग्र लक्ष्य रूपस्य अर्थस्य ज्ञापिका कारिका शब्देन उच्यते इति अक्षरार्थः अस्ति अस्याः कारिकायाः। कस्यचित् पदार्थस्य असाधारण धर्म रूपः लक्षणभूतः यः अर्थः स्वल्पेन सूचनात्मकेन शब्देन बोध्यते यश्च लक्ष्यभूतस्य तस्य पदार्थस्य समग्रान् भेदान् बोधयति सोऽर्थः कारिका कथ्यते यतस्तेन लक्ष्यभेदानां सर्वेषां ज्ञप्तिः क्रियते। ज्ञप्तिः क्रियते अनेन इति कारिका पदस्य निर्वचनम् अस्ति। सेति विधेयानुसारेण स्त्रीत्वेन निर्देशः। यथा गन्धवती पृथिवी इति स्वल्पेन शब्देन बोधितो मृत्प्राशानादि रूपस्य समग्रस्य पृथ्वी भेदस्य ज्ञापकः पृथ्वी लक्षणभूतः गन्धरूपः अर्थः कारिका शब्देन वाच्यः। स एव समग्र पृथ्वी भेद सूचनेन सूत्र शब्देनापि कथ्यते। एवं लक्षण रूपस्य एव अर्थस्य सूत्रं कारिका चेति संज्ञा वर्तते। प्रतिपादके स्वल्प शब्दे सूत्रकारिका शब्दो लाक्षणिको एतत् अभिनव भारत्याम् अभिहितं सूचनात्मकत्वात् सूत्राल्लब्धः यः अर्थः लक्षणात्मकः स एव सम्यक् अति श्रव्यतया वर्णनात्मना इति वृत्तबन्धेन उच्यमानः अल्पैश्च शब्दैः निरूप्यमानः अर्थस्य लक्षणीयस्य प्रकर्ष धर्मान्तराद् व्यवच्छेदं दर्शयन् धर्मः कारिका क्रियते अनेन ज्ञप्तिरिति कारिका लक्षणम् इति यावत् सूत्रश्लोकौ उपचारादिति। एवं कारिकायाः स्वरूपत्रयं प्रतिफलति स्वल्पेन शब्देन बोधितत्वं सकल लक्ष्य बोधकत्वं लक्ष्येतर भेद ज्ञान साधनत्वं च एतत्त्रयं लक्षणे संभवति इति लक्षणं कारिका कथिता। अस्याः प्रतिपादकमपि गद्यात्मकं पद्यात्मकं वा स्वल्पपदं वाक्यं कारिका उच्यते। रसादीनाम् एषा कारिका भर्तेन विभावानुभाव व्यभिचारी इत्यादिना सूत्रेण प्रतिपादयिष्यते। एवं संग्रह विषये कारिका विषये च भर्तेन यत् उक्तं तस्य प्रतिपादनम् अत्र विहितम्। अग्रे वर्तते निरुक्तम्। निरुक्त शब्दस्य कः अर्थः इति प्रतिपादयन् भरतः वदति। नाना नामाश्रयोत्पन्नं निघंटु निगमान्वितं धात्वर्थ हेतु संयुक्तं नाना सिद्धांत साधितं स्थापितोऽर्थो भवेद्यत्र समासेनार्थ सूचकः धात्वर्थ वचनेनेह निरुक्तं तत् प्रचक्षते। यत्र समासेन संक्षेपेन अर्थसूचकः अर्थानां व्यक्तिभेदेन भिन्नानां लक्ष्यभूतानां मृत्प्राशानादि रूपाणां पृथिवी प्रभृति पदार्थ भेदानां सूचकः इतर भेदेन बोधकः गंधादि रूपः अर्थः धात्वर्थ वचनेन मुख्यतो धात्वर्थस्य क्रियायाः वचनेन बोधकेन शब्देन स्थाप्यते संक्षेपेन निर्धार्यते तत् नाना नामा
श्रयोत्पन्नं नाना अनेकानि यानि नामानि कारिका वाक्ये लक्षणवाक्ये वा प्रयुक्तानि सुबन्तपदानि तेषाम् आश्रयेण उत्पन्नं निघण्टु निगमान्वितं निघण्टु निगमाभ्यां निघण्टुः यः रूढपदानाम् अर्थस्य बोधकः शब्दकोशः। रूढपदेषु तेन निघण्टुना निगमेन यौगिकपदेषु प्रकृतिप्रत्ययज्ञापनेन च अन्वितं संबद्धं धात्वर्थहेतुसंयुक्तं लक्षणवाक्ये प्रयुक्तेषु तिङन्तवाक्येषु यो धात्वर्थः क्रियाः तस्याः हेतवश्च कारकानि च तैः संयुक्तं तेषाम् अन्वयस्य प्रदर्शनेन युक्तं नाना सिद्धान्तसाधितं नाना अनेकप्रकाराः ये सिद्धान्ताः सर्वशास्त्रेषु समानशास्त्रेषु च प्रसिद्धाः सिद्धान्ताः प्रमाणभूताः अर्थाः सन्ति तैः साधितम् आक्षेपसमाधानाभ्यां यत् साधनं तेन युक्तं निरुक्तं परीक्षां प्रचक्षते विद्वांसः कथयन्ति इति श्लोकयोः पदानाम् अर्थः विद्यते। अस्य अयम् अभिप्रायः वर्तते लक्षणभूतस्य अर्थस्य आक्षेपसमाधानाभ्यां परीक्षा निरुक्तम् अस्ति। यथा रसः कस्मात् इति आक्षेपः उच्यते यस्माद् रस्यते तस्माद् रसः इति समाधानं भवति। आभ्यां या परीक्षा तद्रूपस्य निरुक्तस्य प्रयोजनं संक्षेपेण अर्थावधारणं वर्तते। अत्र निरुक्ते तस्य गन्धादिरूपस्य लक्षणस्य तद्वाचकस्य वाक्यस्य च परीक्षा भवति येन व्यक्तिभेदेन भिन्नामृतपाषाणादयो लक्ष्यभूताः पदार्थाः समासेन सूच्यन्ते। लक्षणस्य स्थापना निरुक्ते मुख्यतः क्रियायाः वचनेन भवति सा द्विधा भवति शाब्दी आर्थी च तत्र शाब्दी एवं भवति। लक्षणबोधकेषु गन्धवती पृथिवी भवति इत्यादि रूपेषु वाक्येषु यानि सुबन्तानि तिङन्तानि च पदानि भवन्ति तेषु सुबन्तपदेषु रूढाणां सुबन्तपदानाम् अर्थः शब्दकोशाधारेण यथासम्भवं पर्यायप्रयोगेन वक्तव्यः। यौगिकानां सुबन्तानाम् अर्थः प्रकृतिप्रत्यययोजनया च निरूपणीयो भवति किन्तु तिङन्तपदानाम् अर्थः क्रियाणां कारकाणां च संयोजनं विधाय अर्थो वक्तव्यः। आर्थी परीक्षा लक्षण रूपस्य अर्थस्य भवति। अत्र शास्त्रे प्रसिद्धान् सिद्धान्तान् आश्रित्य आक्षेपः समाधानं च विधीयते। एतादृशं निरुक्तं चतुर्धा भवति इति अभिनव भारती प्रतिपादयति। तत्र प्रथमं केवलं नाम्ना निर्वचनं यथा उलूखलम् इति पदस्य उलूखलं कस्मात् इति आक्षेपः ऊर्ध्वं खम् आकाशो यस्य तद् उलूखलम् इति समाधानम्। अत्र ऊर्ध्वरूपेण नाम्ना ख रूपेण नाम्ना च उलूखल शब्दस्य निर्वचनं वर्तते। द्वितीयं निरुक्तं केवलं धातुना निर्वचनं यथा रस्यते इति रसः इति रसशब्दस्य केवलेन धातुना रसधातुना निर्वचनं भवति। तृतीयं निरुक्तं नाम्ना धातुना च भवति यथा पिशितं मांसं मशनाति इति पिशाचः इति पिशाच शब्दस्य पिशित रूपेण नाम्ना असधातुना च निर्वचनं। चतुर्थं च निरुक्तं समयेन संकेतेन संकेतितार्थबोधकाभ्यां धातुपाठाभिधानकोशाभ्यां भवति। एवं निरुक्तं चतुर्धा नाममात्राश्रयं धातुमात्राश्रयं धातुनामोभयाश्रयं सामयिकं च। तत्रान्त्यं त्रिधा लौकिकं वैदिकं प्रतिशास्त्र पार्षदं च एतत् सर्वं नानानामाश्रयोत्पन्नम् इत्यादिना भरतेन प्रतिपादितम्। एवं भरतेन संग्रहस्य कारिकायाः निरुक्तस्य च स्वरूपं प्रतिपादितम्। एतानि संग्रहकारिका निरुक्तानि उद्देश्य लक्षण परीक्षारूपाः अर्थविशेषाः एव भवन्ति। लक्षणया तेषां प्रतिपादकाः वाक्यविशेषाः अपि संग्रहकारिका निरुक्तपदैः अभिधीयन्ते। एवं अग्रे अस्ति नाट्यवस्तु संग्रह विभागः। नाट्यवस्तुनः संग्रहः पूर्वं
प्रदर्शितः। इदानीं तस्य विभागः भरतेन यः कृतः स विभागः द्रष्टुं शक्यते। विस्तारितः संग्रहः एव विभाग उच्यते। अतः उद्देशरूपात् संग्रहात् विभागो वस्तुतो भिन्नो न भवति। रसादीनां संग्रहाणां विस्ताररूपो विभागो भरतेन यथाक्रमम् उच्यते। तत्र संग्रहस्य विस्तारस्य निरुक्तेन कारिकया च सह रसादी निरूपणस्य च प्रतिज्ञावाक्यम् इदम् अस्ति भरतस्य। संग्रहो यो मया प्रोक्तः समासेन द्विजोत्तमाः विस्तरं तस्य वक्ष्यामि स निरुक्तं स कारिकम्। अत्र रससंग्रह विभागः अस्ति। द्रुहिणेन ब्रह्मणा प्रोक्तः रसानां विभागः नाट्ये अष्टधा वर्तते। श्रृंगारः, हास्यः, करुणः, रौद्रः, वीरः, भयानकः, बीभत्सः, अद्भुतश्च इति उक्तम्। श्रृंगार, हास्य, करुण, रौद्र, वीर, भयानकाः, बीभत्साद्भुत संज्ञौ च चेत्यष्टौ नाट्ये रसा स्मृता। एते ह्यष्टौ रसाः प्रोक्ता द्रुहिणेन महात्मना। अत्र एकादशसु अंगेषु प्राधान्याद् रसानामेव विभागः सर्वप्रथमं प्रदर्शितः। रस एव हि नाट्यं वर्तते। काव्येन द्योतनीयः अर्थः नाट्यम् उच्यते। अयं दृश्यकाव्यानुसन्धानकर्तुः नटस्याभिनयस्य श्रव्यकाव्यपाठककौशलस्य च प्रभावेन निश्चलेन मनसा गृह्यमानतया मानससाक्षात्कारस्य विषयः भवति। असौ काव्यद्योत्यः अर्थः विभावादिरूपेण यद्यपि अनन्तो भवति तथापि काव्यप्रधाननायकस्य स्थायी चित्तवृत्तिरेव मन्यते। यतो हि जडानां विभावादीनां संविदो भोक्तृषु भोक्तृवर्गस्य च प्रधाने नायकरूपे भोक्तरि पर्यवसानं भवति। यथा शाकुन्तले शकुन्तला विषया प्रधाननायक दुष्यन्तगता, शकुन्तला दुष्यन्तो भयगता वा रत्याख्या चित्तवृत्तिः नाट्यं वर्तते। एषा दृश्यकाव्ये नृत्यगीतादियोगेन श्रव्ये च गुणालङ्कारादियोगेन शकुन्तला दुष्यन्तादि विशेष संबंधेन रहिता सती साधारणीभूता सहृदयानपि स्वात्मनि समावेशयति। एषा साधारणी निर्विघ्न संवेदन रूपा चित्तवृत्ति तथा अन्यां चित्तवृत्तिं न जनयति। यथा लौकिकी सा सुख दुख मोहात्मिका अन्याश्चित्तवृत्तिः जनयति। एषा अतएव च लौकिक प्रत्यक्षादि प्रमाणजन्याभ्यः अन्याभ्यः चित्तवृत्तिभ्यः विलक्षणा वर्तते। लोक प्रमाणजन्याः चित्तवृत्तयः हि असाधारणत्वेन सुख दुख मोह स्वभावा भवन्ति। एषा काव्येन प्रतीयमाना स्थायी चित्तवृत्तिः संवेदनस्य विषयांतर संक्रमणस्य अभावेन स्वात्मनि विश्रांति रूपेण रसन पदवाच्येन व्यापारेण विषयीक्रियमाणा रस शब्देन उच्यते। एवं साधारण्येन प्रतीयमाना कथित रसन व्यापार विषय भूता प्रधान स्थायी चित्तवृत्तिरेव रसः स एव च वस्तुतो नाट्यं वर्तते। अस्य फलं विनेयानां व्युत्पत्तिरस्ति। असौ काव्यद्योत्यो रसो वस्तुतः एक एव वर्तते। अतएव न हि रसादृते कश्चिदर्थः प्रवर्तते इति वक्ष्यमाणे पद्ये रसात् इत्यत्र एकवचनं प्रयुक्तम्। अयम् अखण्डः एक एव महारसः श्रृंगारादि रूपेण अष्टधा विभज्यते। ततं तंत्री गतं गेयमवनद्धं च तु पौष्करं घनस्तु तालो विज्ञेयः सुशिरो वंश एव च। अत्र एवकारेण काहलाद्यातोद्यस्य निषेधः सूचितः। अग्रे भरतेन गानसंग्रह विभागः उक्तः। अथ स्वरस्य गानयोगे सति अतीव उपरञ्जकत्वं भवति इति गानसंग्रहस्य विभागः उच्यते। अत्र प्रश्नो भवति यत् स्वरगानयोः को भेद इति। अस्य उत्तरम् अभिनव भारत्यां दत्तं। स्वराः पाठ्यगानसंगृहीता अपि पृथग् उपात्ताः।
केवलानामपि प्रयोगोपरञ्जकत्वं यल्लक्ष्यते दृश्यते यत्रान्तरालाप इति प्रसिद्धे तदभ्युपगमार्थम् इति। अस्य कथनस्याभिप्रायो वर्तते यत् स्वरगानयोर्भेदो भवति। स्वरो पाठ्यरहितोऽपि प्रयुज्यमानः रञ्जयति, गानं तु पाठ्यसहितम् एव प्रयुज्यते। अन्तरालापे स्वरस्य रञ्जकत्वं प्रसिद्धमेव। गाने ध्रुवायाः योगो भवति। ध्रुवा गीत्याधारो नियतः पदसमूहः इत्यभिनव भारती वचनेन प्रतीयते। यदर्थ प्राधान्येन अर्थपरत्वेन नियतो जो पदसमूहो यमाश्रित्य गानं क्रियते स ध्रुवा कथ्यते। रंगसंग्रह विभागः एते अभिनयादयः रंगमण्डपे एव प्रदर्श्यन्ते। अतः रंगस्य अभिनयादि सर्वोपकारकत्वेन रंगसंग्रहस्य विभागः उच्यते। स त्रिधा भवति। चतुरस्रः चतस्रः अस्त्रयः कोणाः अस्य इति अर्ष आद्यजन्तः चतस्री शब्दः। तेन चतुष्कोणो वर्गाकारः प्रथमः। विकृष्टः विभागेन कृष्टो दीर्घः न तु चतस्रीषु दिक्षु साम्येन इत्यभिनव भारती वचनेन मध्ये दीर्घ आयताकार इति यावत् द्वितीयः। त्र्यस्रः त्रिकोणः तृतीयश्च उक्तम्। चतुरस्रो विकृष्टश्च रंगः त्र्यस्रश्च कीर्तितः इति। रंगसंग्रहेण एव कक्षानामपि विभागः संगृह्यत इति। पृथक् कक्षा संग्रहः तस्य विभागश्च न उक्तः। एवं भरतेन पंच प्रश्नाः ये कृताः तेषां विषये संग्रह विभागादयश्च उक्ताः। एवमस्मिन् प्रथमे पाठे भवद्भिः इदम् अधीतम्। नाट्यशास्त्रस्य षष्ठाध्यायस्य प्रारम्भे भरतमुनिं प्रति के पंच प्रश्नाः आत्रेय प्रभृतिभिः मुनिभिः विहिताः तद्विषये ज्ञातम्। तदनन्तरम् अत्र प्रतिपादितं भवद्भिः अवगतमपि यत् संग्रहः कारिका निरुक्तं च किम् उच्यते। संग्रहः कारिका निरुक्तं च एते शब्दाः वस्तुतः अर्थस्यैव संज्ञाः सन्ति, किन्तु तदर्थ प्रतिपादके शब्दे एते तदर्थ प्रतिपादिके शब्दे संग्रहादि शब्दस्य प्रयोगः लक्षणया विधीयते। नाट्यवस्तूनां यः अत्र संग्रहः कृतः रसभावादिरूपः, एवं रससंग्रहस्य यः विभागः वर्तते स रससंग्रहस्य विभागः प्रधानरूपेण भवद्भिः अत्र अधीतः। एवं अयं पाठः यः वर्तते प्रथमः पाठः स पूर्णताम् एति। अस्तु भवतां समेषां शम् इति।